श्री अमोघ शिव कवचम। श्री गणेशाय नमः। ओम अस्य श्री शिव कवच स्तोत्र मंत्रस्य ब्रह्मार्षिः अनुष्टुप छंदः श्री सदाशिवरुद्रो देवता ह्रीं शक्तिः रं कीलकं श्रीं ह्रीं क्लीं बीजं श्री सदाशिव प्रीत्यर्थे शिवकवच स्तोत्र जपे विनियोगः करन्यासः। ओम नमो भगवते ज्वलज्वाला मालिने। ओम राम सर्वशक्तिधामने ईशानात्मने अंगुष्ठाभ्याम नमः। ओम नमो भगवते ज्वलज्वाला मालिने। ओम नम रिम नित्यतृप्तिधामने तत्पुरुषात्मने तर्जनीभ्याम नमः। ओम नमो भगवते ज्वलज्वाला मालिने। ओम मम रूम अनादिशक्तिधामने अघोरात्मने मध्यमाभ्याम नमः। ओम नमो भगवते ज्वलज्वाला मालिने। ओम श्रीं रैं स्वतंत्रशक्तिधामने वामदेवात्मने अनामिकाभ्याम नमः। ओम नमो भगवते ज्वलज्वाला मालिने। ओम वाम रौं अलुप्तशक्तिधामने सद्योजातात्मने कनिष्ठिकाभ्याम नमः। ओम नमो भगवते ज्वलज्वाला मालिने। ओम यम रह अनादिशक्तिधामने सर्वात्मने करतल करपृष्ठाभ्याम नमः। अथ ध्यानम्। वज्रदंष्ट्रम त्रिनयनम कालकंठमरिंदमं सहस्रकरमत्युग्रं वंदे शंभुमुमापतिं। ऋषभ उवाच अथापरं सर्वपुराणगुह्यं निःशेषपापौघहरं पवित्रं जयप्रदं सर्वविपत्प्रमोचं वक्षामि शैवं कवचं हितायते। नमस्कृत्य महादेवं विश्वव्यापिनमीश्वरं वक्षे शिवमयं वर्म सर्वरक्षाकरं नृणां। शुचौ देशे समासीनो यथावत् कल्पितासनः जितेन्द्रियो जितप्राणश्चिन्तयेच्छिवमव्ययम्। हृत्पुण्डरीकां तरसन्निविष्टं स्वतेजसा व्याप्तनभोवकाशम् अतीन्द्रियं सूक्ष्ममनन्तताद्यं ध्यायेत् परानन्दमयं महेशम्। ध्यानावधूताखिलकर्मबन्धश्चरं चितानन्दनिमग्नचेतः षडक्षरन्याससमाहितात्मा शैवेन कुर्यात् कवचेन रक्षाम्। मां पातु देवोऽखिलदेवतात्मा संसारकूपे पतितं गंभीरे तन्नाम दिव्यं वरमन्त्रमूलं धुनोतु मे सर्वमघं हृदिस्थं। सर्वत्र मां रक्षतु विश्वमूर्तिर्ज्योतिर्मयानन्दघनश्चिदात्मा। अणोरणीयानुरुशक्तिरेकः स ईश्वरः पातु भयादशेषात्। यो भूस्वरूपेण बिर्भीत विश्वं पायात् स भूमेर्गिरिशोष्टमूर्तिः। योपां स्वरूपेण नृणां करोति संजीवनं सोवतु मां जलेभ्यः। कल्पावसाने भुवनानि दग्ध्वा सर्वाणि यो नृत्यति भूरिलीलः। सकालरुद्रोऽवतु मां दवाग्नेर्वात्यादिभीतेरखिलाच्चतापात्। प्रदीप्तविद्युत्कनकावभासो विद्यावराभीतिकुठारपाणिः। चतुर्मुखस्तत्पुरुषस्त्रिनेत्रः प्राच्यां स्थितं रक्षतु मामजस्त्रम्। कुठारवेदाङ्कुशपाशशूलकपालढक्काक्षगुणान्दधानः।
चतुर्मुखो नीलरुचिस्त्रिनेत्रः पायादघोरो दिशि दक्षिणस्यां कुन्देन्दुशङ्खस्फटिकावभासो वेदाक्षमाला वरदाभयाङ्कः त्र्यक्षश्चतुर्वक्र उरुप्रभावः सद्योधिजातो वस्तुमां प्रतीच्यां वराक्षमाला भयटङ्कहस्तः सरोजकिञ्जल्कसमानवर्णः त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीच्यां दिशि वामदेवः वेदाभ्येष्टाङ्कुशपाशटङ्ककपालढक्काक्षकशूलपाणिः सितद्युतिःपञ्चमुखो वतान्मामीशान ऊर्ध्वं परमप्रकाशः मूर्धानमव्यान् मम चन्द्रमौलिर्भालं ममाव्यादथ भालनेत्रः नेत्रे ममाव्याद्भगनेत्रहारी नासां सदा रक्षतु विश्वनाथः पायाच्छ्रुति मे श्रुतिगीतकीर्तिः कपोलमव्यात् सततं कपाली वक्रं सदा रक्षतु पञ्चवक्रो जिह्वां सदा रक्षतु वेदजिह्वः कण्ठं गिरीशोऽवतु नीलकण्ठः पाणिः द्वयं पातु पिनाकपाणिः दोर्मूलमव्यान् मम धर्मबाहुर्वक्षस्थलं दक्षमखान्तको व्यात् मनोदरं पातु गिरीन्द्रधन्वा मध्यं ममाव्यान् मदनान्तकारी हेरम्बतातो मम पातु नाभिं पायात् कटिं धूर्जटिरीश्वरो मे ऊरुद्वयं पातु कुबेरमित्रो जानुद्वयं मे जगदीश्वरो व्यात् जङ्घायुगं पुङ्गवकेतुरव्यात् पादौ ममाव्यत् सुरवन्द्यपादः महेश्वरः पातु दिनादियामे मां मध्ययामेवतु वामदेवः त्रिलोचनः पातु तृतीययामे वृषध्वजः पातु दिनान्त्ययामे पायान्निषादौ शशिशेखरो मां गङ्गाधरो रक्षतु मां निशीथे गौरीपतिः पातु निशावसाने मृत्युञ्जयो रक्षतु सर्वकालम् अन्तःस्थितं रक्षतु शङ्करो मां स्थाणुः सदा पातु बहिःस्थितं मां तदन्तरे पातु पतिः पशूनां सदाशिवो रक्षतु मां समन्तात् तिष्ठतमव्याद्भुवनैकनाथः पायाद्व्रजन्तं प्रथमाधिनाथः वेदान्तवेद्योऽवतु मां निषण्णं मामव्ययः पातु शिवशयानम् मार्गेषु मां रक्षतु नीलकण्ठ शैलादिदुर्गेषु पुरत्रयारिः अरण्यवासादिमहाप्रवासे पायान्मृगव्याध उदारशक्तिः कल्पान्तकोटोपपटुप्रकोप स्फुटाट्टहासोच्चलिताण्डकोशः घोरारिसेनरणवदुर्निवार महाभयाद्रक्षतु वीरभद्रः पत्यश्वमातङ्गघटावरूथ सहस्रलक्षायुतकोटिभीषणम् अक्षौहिणीनां शतमाततायिनां छिन्द्यान्मृडो घोरकुठारधारया निहन्तु दस्यून् प्रलयानलार्चिर्ज्वलत्त्रिशूलं त्रिपुरान्तकस्य शार्दूलसिंहर्क्षवृकादिहिंस्त्रान् सन्त्रासयत्वीषधनूपिनाकः दुःस्वप्नदुःशकुनदुर्गतिदौरमनस्य दुर्भिक्षदुर्व्यसनदुःसहदुर्यशांसि उत्पाततापविषभीतिमसद्ग्रहार्ति व्याधिंश्च नाशयतु मे जगतामधीशः ॐ नमो भगवते सदाशिवाय सकलतत्त्वात्मकाय सर्वमन्त्रस्वरूपाय सर्वयन्त्राधिष्ठिताय सर्वतन्त्रस्वरूपाय सर्वतत्त्वविदूराय ब्रह्मरुद्रावतारिणे नीलकण्ठाय पार्वतीमनोहरप्रियाय सोमसूर्याग्निलोचनाय भस्मोद्धूलितविग्रहाय महामणिमुकुटधारणाय माणिक्यभूषणाय सृष्टिस्थितिप्रलयकालरौद्रावताराय
दक्षाध्वरध्वंसकाय महाकाल भेदनाय मूलाधारैक निलयाय तत्वातीताय गंगाधराय सर्वदेवाधिदेवाय षडाश्रयाय वेदांतसाराय त्रिवर्ग साधनायानंत कोटि ब्रह्मांड नायकायानंत वासुकी तक्षक कर्कोटक शंख कुलिक पद्म महापद्मेत्यष्ट महानाग कुलभूषणाय प्रणवस्वरूपाय चिदाकाशाय आकाशदिक्स्वरूपाय ग्रहनक्षत्रमालिने सकलाय कलंकरहिताय सकललोकैककर्त्रे सकललोकैकभर्त्रे सकललोकैकसंहन्त्रे सकललोकैकगुरवे सकललोकैकसाक्षिणे सकलनिगमगुह्याय सकलवेदान्तपारगाय सकललोकैकवरप्रदाय सकललोकैकशंकराय शशांकशेखराय शाश्वतनिजावासाय निराभासाय निरामयाय निर्मलाय निर्लोभाय निर्मदाय निश्चिंताय निरहंकाराय निरंकुशाय निष्कलंकाय निर्गुणाय निष्कामाय निरुपप्लवाय निरवद्याय निरंतराय निष्कारणाय निरंतकाय निष्प्रपंचाय निस्संगाय निर्द्वंद्वाय निराधाराय नीरागाय निष्क्रोधाय निर्मलाय निष्पापाय निर्भयाय निर्विकल्पाय निर्भेदाय निष्क्रियाय निस्तुलाय निस्संशयाय निरंजयाय निरुपम विभवाय नित्य शुद्ध बुद्ध परिपूर्ण सच्चिदानंदाद्वयाय परम शांत स्वरूपाय तेजो रूपाय तेजोमयाय जय जय रुद्र महारौद्र भद्रावतार महाभैरव काल भैरव कल्पांत भैरव कपालमालाधर खट्वांग खड्ग चर्म पाशांकुश डमरु शूल चाप बाण गदा शक्ति भिंदी पाल तोमर मुसल मुद्गर पाश परिघ भुशुंडी शतघ्नि चक्राद्यायुध भीषण कर सहस्र मुख दंष्ट्रा कराल वदन विकटाट्टहास विस्फारित ब्रह्मांड मंडल नागेन्द्र कुंडल नागेन्द्र हार नागेन्द्र वलय नागेन्द्र चर्म धर मृत्युंजय त्र्यंबक पुरांतक विश्वरूप विरूपाक्ष विश्वेश्वर वृषभवाहन विष विभूषण विश्वतो मुख सर्वतो रक्ष रक्ष माम ज्वल ज्वल महामृत्युमपमृत्युभयम् नाशय नाशय चोर भय मुत्सादयोत्सादय विष सर्प भयम् शमय शमय चोरान् मारय मारय मम शमनुच्चाटयोच्चाटय त्रिशूलेन विदारय कुठारेण भिन्धि भिन्धि खड्गेन छिन्धि छिन्धि खट्वांगेन विपोथय विपोथय मुसलेन निष्पेशय निष्पेशय बाणै संताडय संताडय रक्षांसि भीषय भीषय शेषभूतानि निद्रावय कूष्मांडवेताल मारीच ब्रह्म राक्षस गणान् संत्रासय संत्रासय ममाभय कुरु कुरु वित्रस्तम् मामाश्वासयाश्वासय नरक महाभयान् मामुद्धर संजीवय संजीवय क्षुत्रुंगभ्यां मामाप्याय आप्याय दुःखातुरं मामानंदयानंदय शिवकवचेन मामाच्छादयाच्छादय मृत्युंजय त्र्यंबक सदाशिव नमस्ते नमस्ते नमस्ते। ऋषभ उवाच इत्येतत् कवचं शैवं वरदं व्यावृतं मया सर्वबाधा प्रशमनं रहस्यं सर्वदेहिनां यस्सदा धारयेन्मर्त्यः
शैवं कवचमुत्तमं न तस्य जायते क्वापि भयं शंभोरनुग्रहात् क्षीणायु अप्राप्त मृत्युर्वा महारोगः तोऽपि वा सद्य सुखमवाप्नोति दीर्घमायुश्च विन्दति सर्वदारिद्र्यशमनं सौमंगल्यविवर्धनं यो धत्ते कवचं शैवं सदेवैरपि पूज्यते महापातकसंघातैर्मुच्यते चोपपातकैः देहान्ते मुक्तिमाप्नोति शिववर्मानुभावतः त्वमपि श्रद्धया वत्स शैवं कवचमुत्तमं धारयस्व मया दत्तं सद्य श्रेयो यवाप्स्यसि सूत उवाच इत्युक्त्वा ऋषभो योगी तस्मै पार्थिवसूनवे ददौ शंखं महारावं खड्गं चारिनिषूदनं पुनश्च भस्म सम्मन्त्र्य तदंगं परितो स्पृशत् गजानां षट्सहस्रस्य द्विगुणस्य बलं ददौ भस्म प्रभावात् संप्राप्त बलैश्वर्यधृति स्मृतिः सराजपुत्रः शुशुभे शरदर्क इव श्रिया तमाह प्राञ्जलिं भूयः स योगी नृपनन्दनम् एष खड्गो मया दत्तस्तपो मन्त्रानुभावितः शितधारमिमं खड्गं यस्मै दर्शयसे स्फुटं स सद्यो म्रियते शत्रुः साक्षान् मृत्युरपि स्वयम् अस्य शंखस्य निर्लादं ये शृण्वन्ति तवाहिताः ते मूर्छिताः पतिष्यन्ति न्यस्तशस्त्राविचेतनाः खड्गशंखाविमौ दिव्यौ परसैन्यनिवासिनौ आत्मसैन्यस्य पक्षाणां शौर्यतेजोविवर्धनो एतयोश्च प्रभावेण शैवेन कवचेन च द्विषट्सहस्रनागानां बलेन महतापि च भस्मधारणसामर्थ्याच्छत्रुसैन्यं विजेष्यसि प्राप्य सिंहासनं पित्र्यं गोप्तासि पृथिवीमिमां इति भद्रायुषं सम्यगनुशास्य समातृकम् ताभ्यां पूजितः सोऽथ योगी स्वैर्यगतिर्ययौ इति श्रीस्कन्दपुराणे एकाशीतिसाहस्त्र्यां तृतीये ब्रह्मोत्तरखण्डे अमोघशिवकवचं समाप्तम् साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः ॐ